ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तद्धितेषु चातुरर्थिकप्रकरणे भवामः। अस्य चातुरर्थिकप्रकरणस्य अस्माकं क्रमे प्रथमः पाठः गतपाठः प्रवृत्तः। तस्मिन् प्रथमे पाठे अस्माभिः अस्मिन् प्रकरणे येषु मुख्येषु चतुर्षु अर्थेषु प्रत्ययाः भवन्ति ते चत्वारः अर्थाः चतुर्भिः सूत्रैः क्रमशः पठिताः। तत्र प्रथमः अर्थः तदस्मिन्नस्ति इति देशे तन्नाम्नि इति। तस्य उदाहरणम् उदुम्बराः सन्ति अस्मिन् देशे इति औदुम्बरः देशः इति तत्र साधितम्। तत्र उदुम्बर इति अस्मात् शब्दात् यथाविहितत्वेन अणप्रत्ययः भवति, परन्तु तत् अस्मिन् अस्ति इति तत्र अर्थः भवति। अपि च अस्मिन् अर्थे प्रत्ययः भवति। तत्र प्रकृतिप्रत्ययसमुदायेन अथवा नाम तत्र प्रकृतेः यत् स्वरूपं वर्तते तत् स्वरूपद्वारा एव, नाम शब्दस्वरूपं यद् वर्तते अथवा प्रकृत्या यन्नाम उच्यते अथवा या आख्या प्रकृत्या ज्ञायते तदाख्यायां नाम तन्नाम्नि देशे तन्नाम्नि नाम तन्नाम्ना देशनाम अपि यदि गम्यमानं भवति तर्हि तत्र यथाविहितं प्रत्ययः भवति। प्रत्ययान्तेन प्रकृतिनामके देशे गम्ये इति तत्र तन्नाम्नि देशे इत्यस्य अर्थः अस्माभिः विस्तरेण गतपाठे दृष्टः। तदनन्तरं द्वितीयः अर्थः पठितः तेन निर्वृत्तम् इति। निर्वृत्तन्नाम निर्मितम् इति तस्य अर्थः दृष्टः तत् सूत्रस्य। तत्र उदाहरणं कुशाम्बेन निर्वृत्ता नगरी कौशाम्बी भवति इति, नाम कौशाम्बी नगरी सा भवति इति अस्माभिः तेन निवृत्तम् इत्यस्य अर्थः दृष्टः। ततः तृतीयः अर्थः अत्र दृष्टः तस्य निवासः इति। तत्र तस्य निवासः इत्यस्मिन् अर्थे अपि यथाविहितं प्रत्ययः भवति। शिबीनां निवासः देशः शैबः इति तस्य उदाहरणमपि अस्माभिः तत्र दृष्टं। किञ्च ततः परं तत्र चतुर्थः अर्थः दृष्टः अदूरभवश्च इति, नाम दूरे न भवति यत् अथवा दूरे अस्ति यत् तन्न, तत्र निषेधः उच्यते। न दूरभवः अदूरभवः इत्यस्मिन् अर्थे अपि तत्र यथाविहितं प्रत्ययः भवति। अतः तत्र उदाहृतं विदिशायाः अदूरभवं नगरं वैदिशम् इति। तत्र एते चत्वारः अर्थाः अत्र पठिताः। तत्र अदूरभवश्च इत्यत्र चकारग्रहणप्रयोजनमपि अस्माभिः दृष्टं। तत्र विद्यमानेन चकारेण तत्र इतः प्राक् ये त्रयः अर्थाः उक्ताः भवन्ति ते त्रयोऽपि अर्थाः अत्र सन्निधाप्यन्ते। नाम ते त्रयः अर्थाः एतेन सूत्रेण सह अत्र स्थाप्यन्ते। कुतः? यतः इतः अग्रे चातुरर्थिकप्रकरणे पठ्यमानेषु सूत्रेषु एतेषां चतुर्णामपि अर्थानां तत्र उपस्थितिः स्यात्। नाम एतेषां चतुर्णामपि अर्थानाम् अनुवृत्तिः उत्तरोत्तरम् अस्य प्रकरणस्य सूत्रेषु यथा स्यात्, अनुवृत्तिः यथा तत्र लभ्येत, तदर्थम् अदूरभवः इत्यनेन एव तत्र नाम विदिशायाः अदूरभवं नगरं वैदिशम् इति सिद्धेः तत्र चकारग्रहणस्य किञ्चन विशिष्टं प्रयोजनं भवति, यच्च अस्माभिः गतपाठे विस्तरेण चर्चितम्, अधुना च स्मृतम्। एतावत् पठित्वा ततः परम् अस्माभिः तत्र सूत्रं पठितम् ओरञ् इति। तत्र
ओरै इति यत् सूत्रं तेन सूत्रेण किमुच्यते चेत् तत्र उकारान्तः यः शब्दः तस्मात् चातुरर्थिके अर्थे अञ् इति प्रत्ययः भवति। स च अञ् इति प्रत्ययः ङित् भवति। सः अणः अपवादः इति मूले एव ग्रन्थकारेण उक्तं। सम्यक्। तेन कक्षतुः वर्तते अस्मिन् देशे इति काक्षतवम् इति उदाहरणम् अस्माभिः साधितं। कक्षतु अञ् गुणः अर्थात् ओर्गुणः इत्यनेन तत्र उकारस्य गुणः भवति। कक्षतो अ आम्, तत्र आदिवृद्धिः अपि कर्तव्या। यथा अञ् ङित् अस्ति, अतः काक्षतो अ अवादेशे सति काक्षतव् अ काक्षतव, तदनन्तरं तत्र सुप्रत्ययः अं पूर्वरूपादिकं कृत्वा काक्षतवम् इति रूपं सिद्ध्यति इति अस्माभिः दृष्टं। तत्र विशिष्टः एकः अंशः ज्ञातः, यत् तत्र नाम नदीवाचकः यदि शब्दः कश्चन वर्तते स्त्रीलिङ्गः उकारान्तः, तस्मात् तु अयम् अञ् प्रत्ययः न भवति। तत्र तु नद्यां मतुप् इति परत्वात् मतुप् एव तत्र उपतिष्ठते। अतः तत्र इक्षुमती इति तत्र उदाह्रियते। इक्ष्वः सन्ति अस्मिन् देशे, अथवा इक्षवः सन्ति अस्मिन् तत्र देशविशेषे, नाम नद्याः देशविशेषः कश्चन वर्तते, तीरविशेषः इत्यर्थः। इति कृत्वा सा नदी इक्षुमती नदी भवति इति तत्र उक्तं। नाम कश्चन सैद्धान्तिकः विचारः उक्तः। ततश्च अस्माभिः अग्रिमं सूत्रं तत्र आरब्धं। तच्च सूत्रं मतोश्च बह्वजङ्गात् इति। तस्मिन् सूत्रे तत्र तस्य पदच्छेदः दृष्टः, तस्य अस्माभिः सूत्रार्थः अपि कृतः। अस्य सूत्रार्थत्वेन अस्माभिः पठितं यत् तत्र बह्वच अङ्गं यस्य मतुपः, नाम यस्य मतुपः अङ्गं बहुवच अस्ति, तदन्तात् अञ् नाण्, नाम तस्मात् अञ् इत्येव प्रत्ययः भवति, अण् प्रत्ययस्तु न भवति इति तत्र उच्यते। ततः परम् इदानीम् अस्माभिः अत्र विद्यमानस्य उदाहरणस्य चर्चा कर्तव्या अस्ति। उदाहरणम् अस्माभिः इदानीम् अग्रिमे पाठे द्रष्टव्यं वर्तते। इतः पूर्वं व्याख्यायाः अन्तिमा पङ्क्तिः या अस्माभिः पठिता सा इत्थं द्रष्टव्या। काक्षतवमिति कक्षतुरित्यस्मिन् इत्यादिविग्रहः, तदनन्तरम् आरभ्यते किं मतोश्च इति। ततः अग्रे साक्षात् व्याख्यात्रा उदाहरणस्य चर्चा कृता अस्ति, अतः वयम् इदानीम् उदाहरणं साधयिष्यामः। सूत्रार्थस्तु ग्रन्थकारेण स्वयमेव उक्तः, यस्य च स्पष्टीकरणम् अस्माभिः कृतम्। एवञ्च तत्र चातुरर्थिकप्रकरणस्य एषः नाम तत्र प्रथमः पाठः आसीत्। अधुना चातुरर्थिकप्रकरणस्य अस्य द्वितीयस्य पाठस्य आरम्भः भवति। तत्र अग्रे उदाहरति सैद्ध्रकावतम् इति। पश्यन्तु, व्याख्याता कथयति सैद्ध्रकावतम् इति नाम सिद्ध्रकावान् अस्मिन् अस्ति इत्यादयः चत्वारः अर्थाः इति। नाम कश्चन वर्तते, सः सिद्ध्रकावान् वर्तते, एवं खलु। तत्र सैद्ध्रकावान् अस्मिन् अस्ति इति वा अर्थः, प्रथमः अर्थः। तत्र सिद्ध्रकावता निर्वृत्तम् इति वा अर्थः। सिद्ध्रकावतां निवासः इति वा विग्रहः भवितुमर्हति। सिद्ध्रकावतः अदूरभवः इति वा तत्र अर्थः स्वीकर्तुं शक्यते। कथयति अग्रे, यथा यथं बोध्याः, नाम प्रसङ्गानुसारं तत्र एतेषाम् अर्थानां तत्र सङ्गतिः अस्माभिः अत्र
एतावदुक्त्वा न उदाहरणस्य सिद्धिः कर्तव्या अस्ति। अस्मिन् उदाहरणे सूत्रार्थस्य सङ्गतिः कथं तद् द्रष्टव्यं वर्तते। किमुक्तं बह्वच अङ्गं यस्य मतुपः तदन्तात् ऐ नाण् इति। तर्हि प्रकृते सिद्ध्रकावान् अथवा सिद्ध्रकावत् इति यः मूलशब्दः तत्र प्रत्ययः कः इति चेत् मतुप् इति प्रत्ययः। केन तदस्यास्त्यस्मिन् इति मतुप् इत्यनेन सूत्रेण मतुप् प्रत्ययः क्रियते। कस्मात् शब्दात् क्रियते इति चेत् सिद्ध्रका इत्यस्मात् शब्दात् क्रियते। तर्हि मतुप् प्रत्ययः सिद्ध्रका इति शब्दः, तर्हि प्रकृतिः का इति चेत् प्रकृतिः सिद्ध्रका वर्तते इति। तर्हि प्रत्ययः कः? प्रत्ययः तत्र मतुप् वर्तते। अपि च इदम् अङ्गमपि वर्तते, नाम यस्मात् प्रत्ययः विधीयते तद् अङ्गं भवति। अतः सिद्ध्रका इति अङ्गम् अपि अस्ति। अतः तत्र नाम अस्माकं पश्यन्तु सूत्रार्थं पश्यन्तु बह्वच अङ्गं यस्य मतुपः। तर्हि अत्र सिद्ध्रका मतुपः मत् अवशिष्यते। सिद्ध्रका मत्, सिद्ध्रका शब्दात् मतुप् प्रत्ययः कृतः। तर्हि अस्य मतुपः अङ्गं किं नाम यस्मात् इदं मतुप् एषः मतुप् इति प्रत्ययः विहितः। कस्मात् विहितः? सिद्ध्रका इत्यस्मात् विहितः। तर्हि सिद्ध्रका इत्येव तत्र अङ्गं भवति इति स्मर्तव्यं। तच्च बह्वच अङ्गं वर्तते। तस्मिन् बहवः अचः वर्तन्ते। सि इत्यत्र इकारः, ध्र इत्यत्र अकारः, का इत्यत्र पुनः आकारः, एतावन्ति अङ्गानि अत्र वर्तन्ते। सम्यक्। तर्हि यदपेक्षितं तल्लब्धम्। अतः मतुपः किमुक्तं बह्वच अङ्गं यस्य मतुपः तदन्तात् अञ् नाण्, नाम तदन्तात् ऐ प्रत्ययः एव भवति, अण् प्रत्ययस्तु न भवति इति। अतः तदेव चतुर्षु अपि विग्रहेषु चतुर्षु अपि अर्थेषु ये अर्थाः आरम्भे उक्ताः तेषु कश्चन युक्तः अर्थः यदि वर्तते, नाम प्रसङ्गानुरोधेन यस्य सङ्गतिः अपि भवति, तादृशम् अर्थं स्वीकृत्य सिद्ध्रकावत् इत्यस्मात् तत्र शब्दात् मतोश्च बह्वजङ्गात् इत्यनेन सूत्रेण ऐ इति प्रत्ययः क्रियते। तर्हि सिद्ध्रकावत् ऐ। अपि च आदिवृद्धिः, ऐ इति ङित् अस्ति अतः आदिवृद्धिः। सैध्रकावत् अ, समीचीनं। ततः सैध्रकावत् अ मेलनेन सैध्रकावत इति जायते। ततः सुप्रत्ययः सस्य ऋत्वे विसर्गे सति सैध्रकावतं नैव सुस्थाने अम् इति आदेशं विधाय सैध्रकावतम् इति रूपं तत्र सिद्ध्यति। अस्य प्रयोगस्य कः अर्थः इति चेत् तदेव चातुरर्थिकाः द्रष्टव्याः। तेषु कश्चन सङ्गतः अर्थः अत्र यदि युज्यते तर्हि नूनमेव तस्य विधानम् अस्माभिः कर्तुं शक्यते इति। सम्यक् भवतु। ततः अत्र प्रत्युदाह्रियते। मूले तत्र प्रत्युदाहरणम् उपस्थापयति। बह्वच किम् आहिमतम् इति तत्र उच्यते अहिमान् अस्मिन् अस्ति इत्यादयः अर्थाः। कस्य? आहिमतम् इत्यस्य। सम्यक्। तर्हि प्रकृते तु ऐ न भवति परन्तु अणेव भवति। कुतः? यतः बह्वच नास्ति एषः शब्दः। कः शब्दः? यस्मात् बह्वच इति विहितः। यस्मात् पदात् बह्वच इति क्षन्तव्यः। यस्मात् पदात् मतुप् इति विहितः, सः बह्वच नास्ति, सः तु द्व्यचेव अस्ति। तर्हि अत्र कस्मात् मतुप् कृतः इति चेत् अहि शब्दात् मतुप् कृतः। अहिः अस्य अस्ति अथवा अहिः अस्मिन् अस्ति इत्यस्मिन् अर्थे तत्र मतुप् प्रत्ययः विधीयते। तदस्यास्त्यस्मिन् इति मतुप्, अतः अहिमत् इति जायते। तस्य पुल्लिङ्गे एकवचने अहिमान् एवं रूपाणि एवं रूपं भवति। द्विवचने अहिमन्तौ, बहुवचने अहिमन्तः एवं रीत्या। यथा बुद्धिमान् बुद्धिमन्तो बुद्धिमन्तः एवमेव प्रकृते अपि तत्र अहिमतम् इति साध्यते। नाम तदेव उक्तेषु चतुर्षु अर्थेषु कश्चन
योग्यः अर्थः तत्र स्वीकर्तव्यः। अहिमान् अस्ति अस्मिन् देशे इति वा अर्थः तत्र स्वीकर्तव्यः। अहिमाञ्चकः अहिः यस्य अस्ति यस्मिन् वा अस्ति। अहिशब्दस्य च कोशगताः सर्पादयः अर्थाः द्रष्टव्याः, तदनुसारम् अत्र सङ्गतिः कर्तव्या इति अर्थः। समीचीनं। तर्हि तत्र व्याख्याता कथयति अहिशब्दस्य द्व्यच्कत्वात् ऐनेति भावः। नाम अहिशब्दात् नाम यत् मधुबन्तम् अस्ति तद् बहुवचकत्वं तस्य नास्ति, तस्य द्व्यचकत्वम् एव वर्तते। तस्य द्व्यचकत्वम् एव वर्तते इति कृत्वा तस्मात् ऐ प्रत्ययः न भवति, अपि तु तत्र नाम अण् प्रत्ययः एव भवति। अतः तत्र अहिमत् अण् आदिवृद्धिः आहिमत् आहिमत सु अं पूर्वरूपादिकं कृत्वा नैव पूर्वरूपप्रसङ्गः नास्ति, सु अं वर्णमेलनं कृत्वा आहिमतम् इति रूपं सिद्धं भवति। सम्यक् इति अत्र इदं प्रथमं प्रत्युदाहरणं दत्तम्। अग्रे किमुच्यते ग्रन्थकारेण तत् पश्यामः। अङ्गग्रहणं बहुवच इति तद्विशेषणं यथा स्यात्, मत्वन्तविशेषणं मा भूत् इति। नाम अङ्गग्रहणम् एतदर्थं कृतं यत् बहुवच इति पठितं खलु, तद् बहुवच यस्मात् मतुप्रत्ययः विहितः तस्य एव विशेषणं भवतु, मतुबन्तस्य विशेषणं न भवतु। किं बहुवच इति, एवं खलु। अतः प्रकृते मतुप् तादृशात् अङ्गात् यदि कृतं भवति यस्मिन् बहवः अचः वर्तन्ते, यथा सैद्ध्रकाव्रतम् इति दृष्टमेव खलु, क्षन्तव्यः, सैद्ध्रकावतम् इति दृष्टम् एव किल। तत्र सिद्ध्रका इति बहुवचकात् तत्र मतुप् इति प्रत्ययः क्रियते। अतः प्रकृते अङ्गग्रहणं यदि अङ्गग्रहणं न क्रियेत तर्हि सूत्रार्थः सूत्रं कियत् स्यात्, मतोश्च बहुवचः इति स्यात्। तर्हि मतुबन्तस्य एव बहुवच इति विशेषणं भवति स्म। अङ्गग्रहणेन तु नाम तादृशं मतुबन्तं तादृशं मतुबन्तं यत्र मतुप्रत्ययः बहुवच् शब्दात् बहुवचकात् शब्दात् विहितः भवति इति। अतः तत्र नाम अङ्गग्रहणसामर्थ्यात् मतुप् यस्मात् विहितः तद् अङ्गमत्र गृह्यते इति, तस्य विशेषणम् अत्र अङ्गम् इति भवति, न तु मतुबन्तस्य। नाम मतुबन्तम् अत्र बहुवचकत्वेन न परिगण्यते, परन्तु मतुप् यस्मात् विहितः तस्य बहुवचकत्वम् अस्ति वा न वा इति परिगणनार्थं प्रकृतसूत्रे अङ्गग्रहणं कृतम् इति भावः। अङ्गं च किं भवति इति वयं जानीमः, यस्मात् प्रत्यये विधिस्तदादिप्रत्ययङ्गम् इति इत्यादिविधानम् अस्माभिः पठितपूर्वमेव। समीचीनम् इति अयं विशेषः अत्र वर्तते। इदानीम् अग्रे प्रकृते सूत्रम् उच्यते, अग्रिमं सूत्रं बह्वचः कूपेषु इति। तस्य सूत्रस्य विग्रहः द्रष्टव्यः। बह्वचः इति एकं पदं वर्तते, पञ्चमी विभक्तेः एकवचनं वर्तते। कूपेषु इति सप्तमी विभक्तेः एकवचनं वर्तते। तत्र बहवः अचः यस्मिन् तद् बह्वच्, तस्मात् बह्वचः एवं रीत्या बहुव्रीहिः भवति नपुंसकलिङ्गे। इदं पदं बह्वचः इति, नाम बह्वचः इत्यत्र विद्यमानः शब्दः नपुंसकलिङ्गे। प्रकृतसूत्रं प्रति मतोश्च बहुवचङ्गात् नैव, नाम तस्मात् ओरञ् इत्यस्मात् सूत्रात् ऐ इति अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च
एतेषामपि तत्र अनुवर्तनम् अस्ति। ततः सूत्रार्थः द्रष्टव्यः। तत्र व्याख्याता किमपि कथयति वा इति द्रष्टव्यम्। आम्, व्याख्यात्रा सूत्रार्थः उच्यमानः वर्तते, यद्यपि मूले अपि तत्र शेषपूर्णेन सूत्रार्थकथनं कृतं वर्तते। मूले किमुक्तम्? अणोपवादः तावदेव उक्तम्। व्याख्याता कथयति किम्? बफचः प्रातिपदिकात् ऐं चतुर्षु अर्थेषु अणोपवादः, अर्थात् बफच् प्रातिपदिकं यद् वर्तते तस्मात् प्रातिपदिकात् ऐं प्रत्ययः भवति उक्तेषु चतुर्थेषु अर्थेषु। ते च अर्थाः तदस्मिन्नस्ति ते देशे तन्नाम्नि तेन निर्वृत्तं तस्य निवासः अदूरभवश्च इति तत्र चतुर्भिः सूत्रैः पठितम् अस्माभिः, अथवा चतुस्सूत्र्या सह ते चत्वारः अर्थाः ज्ञाताः। अणोपवादः, अणः अयम् अपवादो भवति। ततः तत्र उदाह्रियते, मूले पश्यन्तु उदाहरणं। दीर्घवरत्रेण निर्वृत्तः दैर्घवरत्रः कूपः इति। नाम प्रकृते कूपार्थः एव अपेक्षितः इत्यपि अस्ति विशेषः। अर्थात् बफच यत् प्रातिपदिकं तस्मात् प्रातिपदिकात् कूपेषु अभिधेयेषु, खलु, नाम निर्मितः शब्दः, नाम यत् अस्माभिः साधनीयम् अत्र रूपं, तेन कूपः अवगम्यमानः स्यात्। कूपः न, कूपाः अवगम्यमानाः स्युः, एवं खलु। अतः तत्र दीर्घवरत्रेण निर्मितः कूपः दैर्घवरत्रः इति रूपं साध्यते। कश्चन जनः, तस्य नाम दीर्घवरत्रा इति, तेन निर्वृत्तः कूपः, नाम प्रकृते यत्किमपि निर्वृत्तम् इति न, तेन निर्वृत्तम् इति यः अर्थः आगच्छति, तेन यत्किमपि निर्वृत्तम् इति न, परन्तु तेन यस्य निर्माणं क्रियते सः कूपः एव स्यात् यत्र, एषा विवक्षा वर्तते। अतः तादृशः कूपः दैर्घवरत्रः कूपः भवति। सम्यक्। तर्हि दीर्घवरत्र इत्यस्मात् तत्र ऐ प्रत्ययः एतेन भवति। अग्रे वयं जानीमः, दीर्घ इत्यत्र यः ईकारः तस्य वृद्धिः भवति दैर्घवरत्र अण्, भत्वात् अलोपः दैर्घवरत्र सुप्रत्ययः सस्य ऋत्वविसर्गे सति दैर्घवरत्रः इति रूपं तत्र सिद्धं भवति। समीचीनम्। अतः अयं विशेषः अत्र दृष्टः। तर्हि गतसूत्रे अस्माभिः बफच्कात् तत्र प्रत्ययः भवति, परन्तु क्व यत्र बफच्कात् मतु प्रत्ययः विहितः भवति तत्र ऐ प्रत्ययः भवति। नाम यत्र मतु प्रत्ययः बफच्कात् विहितः भवति तादृशात् मतुबन्तात् तत्र ऐ इति प्रत्ययः मतोश्च बफजङ्गात् इत्यनेन विधीयते। प्रकृते तु मतुबन्धं नापेक्षितं, परन्तु यः शब्दः वर्तते यस्मात् साक्षात् ऐ प्रत्ययः विधातव्यः वर्तते सः बफच् स्यात् इति अपेक्षा अस्ति, एवं खलु। ऐ इति तत्र ञित् भवति, नाम तस्य ञकारस्य इतसंज्ञा भवति इति कृत्वा तस्य तत्र स्वरे प्रयोजनं भवति। नित्यादिर्नित्यम् अथवा ञित्स्वराः तत्र ये विहिताः वर्तन्ते ते प्राप्नुवन्ति, ये च अणि सति न भवन्ति इति प्रयोजनं भवति। भवतु। अग्रे सूत्रं वर्तते उदक् च विपाशः इति अग्रिमं सूत्रं। तत्र उदक् प्रथमाविभक्तेः एकवचनं भवति।
ततश्च च इति पदम् अव्ययपदं भवति। विपाशः, विपाशः इति विपाश् इति सकारान्तस्य पञ्चमी विभक्तेः एकवचनान्तं रूपं भवति। बफचः कूपेषु इत्यस्मात् सूत्रात् कूपेषु इति अनुवर्तते। ओरञ् इत्यस्मात् सूत्रात् ऐ, तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वमपि लभ्यते। समीचीनम्। उदक्, उदक् अर्थात् उत्तरदेशः, एवं खलु। उत्तरदिक् अथवा उत्तरदेशः तत्र उदक् शब्देन अस्माभिः अवगन्तव्यः भवति। एवं किल। एकः शब्दः उदका इति भवति, तस्य उदकम् इति रूपं भवति प्रथमाविभक्तेः एकवचने। सः शब्दः नास्ति अत्र, अत्र उदक् इति शब्दः अस्ति इति अवधानं कर्तव्यम्। समीचीनम्। आं, तर्हि तत्र मूले किं कथयति तत् पश्यामः। मूले विपाशः उत्तरे कूले ये कूपाः तेषु अञ् इति भवति इति। नाम विपाशनदी वर्तते, तस्याः उत्तरे कूले इत्युच्यते, एवं किल। तत्र कूलशब्दस्य अर्थः भवति नद्याः जलसमीपस्थानम् इति। तीरं, तटं, तटः इत्यपि अर्थाः भवन्ति कूलशब्दस्य। अतः विपाशनद्याः यद् उत्तरं कूलम् अर्थात् उत्तरं यत् तीरम् अथवा उत्तरः यः तटः, तटः तटीतटम् इति त्रिषु लिङ्गेषु भवति खलु, पूर्वं श्रुतं स्यात् भवद्भिः। प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति सूत्रे। अतः किं मूले किमुक्तं? विपाशः विपाशः अर्थात् विपाश इत्याख्या या नदी वर्तते तस्याः उत्तरे कूले, उत्तरे तीरे ये कूपाः ते यदि विवक्षिताः भवन्ति तेषु तत्र विवक्षितेषु अथवा तेषु वक्तव्येषु ऐ प्रत्ययः भवति चातुरर्थिकेषु अर्थेषु अथवा चातुरर्थिके अर्थे इति। तर्हि तत्र उदाहरणमग्रे साधयिष्यते। ततः पूर्वं कथयति ग्रन्थकारः, व्याख्याता तु एतावदेव कथयन् अस्ति। किं? विपाशशब्दः शकारान्तः नदीविशेषवाची तावदेव इत्येव कथयति। अन्यत् एतेन अत्र व्याख्याविषये किमपि नोक्तं। समीचीनं। भवतु। नाम किं कथयति मूले? अबह्वजर्थ आरम्भः इति उक्तवान् खलु। नाम कूपेषु बह्वच शब्देभ्यः नाम बह्वचकाः ये सन्ति शब्देभ्यः तेभ्यः ऐं प्रत्ययः भवति कूपेषु वक्तव्येषु, परन्तु चातुरर्थिके अर्थे। प्रकृते अर्थाः चातुरर्थिकार्थाः एव वर्तन्ते अत्र, चातुरर्थिकार्थाः एव अत्र वर्तन्ते, परन्तु कूपाः विवक्षिताः वर्तन्ते। अतः अबह्वच् शब्दात् अपि तत्र ऐं प्रत्ययः भवतु, तदर्थम् अयं शब्दः आरब्धः। तत्र उदाह्रियते। मूले पश्यन्तु। दन्तेन निर्वृत्तः दान्तः कूपः। दन्तः जनः कश्चन, तस्य नाम एव दन्तः, एवं किल। तेन निर्वृत्तः नाम तेन यस्य निर्माणं कृतं, यस्य कूपस्य, सः कूपः दान्तः कूपः। तर्हि पश्यन्तु, चातुरर्थिके तेन निर्वृत्तम् इति यः अर्थः, सः अर्थः अत्र वर्तते, परन्तु निर्मितेन रूपेण प्रकृते कूपः विवक्षितः भवति। अतः तत्र अस्मिन् नाम कूपातिरिक्तस्थले एषा व्यवस्था न इति अपि एतेन ज्ञायते, गतसूत्रेणापि एतेन सूत्रेणापि। समीचीनम्। इति
तत्र उदाहरणं प्रत्युदाहरणं मूले उच्यते उदक्किं दक्षिणतः कूपेष्वणेव एवं खलु नाम तत्र उदक् इति ग्रहणं किमर्थं कृतम् एवं किल तर्हि वदति तत्र दक्षिणतः कूपेषु अणेव एवं किल तत्र विपाशनदी या वर्तते तस्याः दक्षिणतीराः ये वर्तन्ते दक्षिणतटाः ये वर्तन्ते तेषु दक्षिणतटेषु तु तेन निवृत्तम् इत्यस्मिन् अर्थे तत्र यः प्रत्ययः भवति सः अण् एव भवति अञ् न भवति एवं किल रूपं तत्रापि इदमेव भवितुमर्हति किं दान्तः कूपः वा न वा प्रयोगः अयमेव स्यात् तत्रापि कूपः दन्तेन एव निर्मितः स्यात् विपाशनद्याः उत्तरतटे अपि दन्तेन एव कूपः निर्मितः अपि च उत्तरतटे अपि दक्षिणतटे अपि तेनैव कूपः निर्मितः उत्तरतटे अपि दक्षिणतटे अपि परन्तु दान्तः इति कथने स्वरभेदः अस्ति विपाशनद्याः उत्तरतः ये वसन्ति ते तत्र तेषां दान्त इति शब्दस्य कथने यः स्वरः उपयुज्यते सः स्वरः दक्षिणतः ये सन्ति तैः नोपयुज्यमानः वर्तते एवं खलु स्वरे भेदः वर्तते यद्यपि अया अपि सः एव दान्तः इति प्रयोगः सिद्ध्यति अणा अपि सः एव दान्तः इति प्रयोगः सिद्ध्यति इति यद्यपि स्पष्टं परन्तु स्वरे भेदः अस्ति तर्हि पश्यन्तु ऋषेः आचार्यस्य पाणिनेः कियत् सूक्ष्मम् अध्ययनम् आसीत् सः लोकं गत्वा दृष्टवान् लौकिकं व्यवहारं सर्वमपि गत्वा दृष्टवान् सः पश्यति यदा सः विपाशनदीं प्रति गतवान् भ्रमणाय अथवा तत्रत्यं भाषा अध्ययनं कर्तुं यदा सः गतवान् तर्हि सः पश्यति ते जनाः अपि दान्ते इति नाम तत्र उत्तरभागे अपि दान्त नाम कूपानां कृते दान्त इति विशेषणं तद्धितान्तं प्रयुज्यमानं वर्तते प्रकृते अपि दान्त इति विशेषणं तद्धितान्तं प्रयुज्यमानं वर्तते नाम उत्तरतः दक्षिणतः अपि प्रयुज्यमानं वर्तते उत्तरतटे अपि प्रयुज्यमानं वर्तते परन्तु अतीव चतुरः सः अतीव चातुर्येण तेषां मुखेन दान्तशब्दस्य उच्चारणसमये यः स्वरभेदः जायमानः आसीत् तं स्वरभेदं सः गृहीत्वा तस्य अनुशासनमेव कृतवान् नाम उत्तरतः ये सन्ति ते ङित् स्वरम् उच्चारयन्तः सन्ति अतः अत्र मया यदि अनुशासनं कर्तव्यं तर्हि दन्तशब्दात् अञ् इति ङित् प्रत्ययः विधातव्यः दक्षिणतः ते दान्त इति शब्दस्य प्रयोगं कुर्वन्तः सन्ति तत्र स्वरविशेषः न श्रूयते ङित् स्वरः न श्रूयते अतः तत्र मया औत्सर्गिकः अण् एव विधातव्यः इति एतादृशी सूक्ष्मेक्षिका अस्माकं सूत्रकारस्य आसीत् इति तत्र अतीव वैशिष्ट्यम् इदं भवति सम्यक् ततः आम् इति प्रत्युदाहरणं सम्पन्नम् तर्हि एतावता उदक्च विपाशः इति सूत्रस्य तत्र विवरणं सम्पन्नं भवति इदानीं वयम् अग्रिमं सूत्रं प्रविशामः अग्रिमं सूत्रं तत्र भवति सङ्कलादिभ्यश्च इति सङ्कलादिभ्यः इति पञ्चमी विभक्तेः एकवचनं भवति च इति अव्ययपदं भवति सम्यक् तर्हि तत्र उच्यते आम् प्रकृते किं किम् अनुवर्तते इति खलु द्रष्टव्यम् इति चेत्
ओरञ् इत्यस्मात् ऐ इति अनुवर्तते। ततश्च तद्धिताः इति आयाति, ज्ञाप्रातिपदिका प्रत्ययः परश्च इति एतत् सर्वमपि प्रकृते लभ्यते। सङ्कलादिः कश्चन गणः यतः विग्रहेण एव ज्ञायते। सङ्कल आदौ येषां ते सङ्कलादयः तेभ्यः सङ्कलादिभ्यः इति। तस्मिन् गणे ये ये शब्दाः पठिताः ते इत्थं सन्ति। कथं? सङ्कल, पुष्कल, उत्तम, उडुप, उद्वेष, उत्पुट, कुम्भ, निधान, सुदक्ष, सुदत्त, सुभूत, सुपूत, सुपूत, पूत अर्थात् पवित्रम्, अस्तु, सुनेत्र, रामङ्गल, सुपिङ्गल, नैव सुमङ्गल, सुपिङ्गल, सूत, सिकत, पूतिका, पूतिका, पूलास, कूलास, निवेश, गवेश, गम्भीर, इतर, आन्, अहन्, लोमन्, वेमन्, चरण, वरुण, बहुल, सद्योज, अभिषिक्त, गोभृत्, राजभृत्, भल्ल, मल्ल, माल्ल एते शब्दाः अस्मिन् गणे वर्तन्ते। अयं सङ्कलादिगणः वर्तते। अग्रे कथयति निर्वृत्तम् इति उपरि कथयति। कूपेषु इति निवृत्तम्। एषः किं लिखति व्याख्याता? निर्वृत्तं तद् अशुद्धं। नाम वकार वृ एतस्य उपरि रेफः न स्थापनीयः, एवं किल? तथैव खलु? यथा मूले किम् उच्यमानं वर्तते? निवृत्तम् अर्थात् कूपेषु इति इत्यस्मिन् अर्थे, अर्थविशेषे ये प्रत्ययाः अथवा याः व्यवस्थाः एतावता उक्ताः तदर्थं तत्र कूपेषु इति यद्वचनं कृतं, यच्च बह्वचः कूपेषु इत्यस्मात् आगच्छदासीत् तस्य निवृत्तिः जाता। तस्य अधुना अत्र सङ्कलादिभ्यश्च सङ्कलादिभ्यश्च इति सूत्रेण सम्बन्धो नास्ति इत्यर्थः। कुतः कथयति? व्याख्यानादिति भावः। व्याख्यानं शरणं नाम इतः अग्रे आरब्धैः उदाहरणैः कूपार्थः नापेक्षिताः, निर्मितैः शब्दैः कूपविशेषणानि नापेक्षितानि, अतः अत्र कूपेषु इत्यस्य अनुवर्तनं न भवति इति एतादृशेन व्याख्यानेन तत्र निर्णयः क्रियते। अग्रे उच्यते अणोपवादः, नाम अणः अयम् अपवादो भवति इत्यर्थः। नाम अनेनापि तत्र तदेव ऐ प्रत्ययः एव खलु विधीयते, परन्तु अणः अपवादः एषः उदाह्रियते। किम्? तत्र सङ्कलेन निर्वृत्तं साङ्कलं, पुष्कलेन निर्वृत्तं पौष्कलम् इति। नाम कश्चन जनः तस्य नाम सङ्कलः, कश्चन अपरः जनः तस्य नाम पुष्कलः इति। तर्हि सङ्कलेन निर्मितं यत् तत् साङ्कलं। तर्हि सङ्कलादिगणे पठितः सङ्कलशब्दः इति कृत्वा तस्मात् ऐ इति प्रत्ययः भवति, स्वरे विशेषः तावदेव। ञितः स्वरश्च अस्माभिः पूर्वप्रकरणेषु सामान्येन श्रुतः, विशेषेण तु स्वरप्रकरणे ज्ञास्यते, एवं किल? ततश्च पौष्कलम् इत्युक्तं खलु, तत्र व्याख्याता कथयन्नस्ति पुष्कलेन निर्वृत्तम् इति विग्रहः, नाम पुष्कलेन निर्वृत्तं पौष्कलम् इति भवति। निर्वृत्तं नाम निर्मितम् इत्यर्थः। सम्यक्। एवमेव अन्यानि तत्र यानि उदाहरणानि सन्ति उक्तानि तेषामपि, नाम ये शब्दाः तत्र अन्ये पठिताः
तान् शब्दानादायापि अस्माभिः रूपाणि साधयितुं शक्यन्ते। उत्तमेन निर्मितम् औत्तमः, उडुपेन निर्वृत्तम् औडुपः इति। अतः एते विशेषाः सन्ति अत्र उदाहरणेषु। विशिष्टाः शब्दाः सन्ति। इतरशब्दः अस्ति, तस्य किं रूपम्? ऐतरः। ततश्च एकं शब्दं पश्यामि, भल्ल, भल्लेन निर्मितं भाल्लः, मल्लेन निर्वृत्तं माल्लः। अन्ये अपि अर्थाः भवितुम् अर्हन्ति। मल्लाः सन्ति अस्मिन् देशे, माल्लः, परन्तु नाम देशनामपि गम्यमानं स्यात्, अन्यथा न कर्तुं शक्यते। सुपूतेन निर्वृत्तं सौपूतः। अस्तु, अलं विचारेण अस्मिन् सूत्रे अग्रे गच्छामः। अग्रे सूत्रं वर्तते, स्त्रीषु सौवीरसाल्वप्राक्षु इति। तत्र स्त्रीषु इति सप्तमी विभक्तेः बहुवचनं भवति, एवं किल? ततः सौवीरसाल्वप्राक्षु इत्यपि सप्तमी विभक्तेः बहुवचनमेव भवति, एवं किल? स्त्रीषु इत्यत्र नैव, सौवीरसाल्वप्राक्षु इत्यत्र विग्रहः ज्ञेयः। तत्र सौवीरश्च साल्वश्च प्राञ्च सौवीरसाल्वप्राञ्चः, तेषु सौवीरसाल्वप्राक्षु एवं विग्रहो भवति। समीचीनम्। ओरै इत्यस्मात् ऐ इत्यनुवर्तते। अपि च तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च ये तत्सर्वमपि लभ्यते। सम्यक्। तत्र उदाह्रियते, व्याख्याता कथयति सौवीर इति मूले उच्यते। नैव, मूले कश्चन सूत्रार्थोऽपि उक्तः खलु, स्त्रीलिङ्गेषु देशेषु वाच्येषु ऐ इति। अर्थात् कोऽर्थः? नाम सौवीरसाल्वप्राक्षु स्त्रीलिङ्गे देशे अभिधेये ज्ञाप्रातिपदिकात् चातुर्थिकः ऐ प्रत्ययः भवति इत्यर्थः। नाम तत्र सौवीरदेशः कश्चन स्यात्, सौवीरप्रान्तः महाप्रान्तः, तस्मिन् विद्यमानः कश्चन देशविशेषः स्यात्, अथवा साल्वदेशः कश्चन स्यात्, अथवा प्राची विद्यमानः कश्चन देशः स्यात्। तादृशदेशे विवक्षिते तत्र तत्तच्छब्दात् ऐ प्रत्ययो भवति इत्यर्थः। अतः एव तत्र किम् उक्तवान्? कौमुद्याः मूले पश्यन्तु, स्त्रीलिङ्गेषु एषु देशेषु, एते देशाः परिगणिताः वर्तन्ते अत्र, सौवीरदेशः, साल्वदेशः, प्राग्देशः इति। अतः एषु देशेषु वाच्येषु ऐ प्रत्ययः स्यात् इति। तर्हि तत्र कथयति व्याख्याता सौवीर इति। मूले उच्यते सौवीरे इति खलु, सौवीर इति अर्थात् सौवीरे। तदनन्तरम् अर्धविरामम् अस्ति, अर्धविरामं स्थापितवान् तदनन्तरम्। अतः उच्यते उदाहरणं वक्ष्यते इति शेषः। नाम सौवीरदेशार्थे उदाहरणम् उच्यते, नाम सौवीरदेशे गम्ये उदाहरणम् उच्यते। कस्मिन् अर्थे? चातुरर्थिके अर्थे। अतः उच्यते अग्रे उदाहरणं दत्तामित्रीनगरी इति। तस्य विग्रहः उक्तः मूले, पश्यन्तु। दत्तामित्रेण निर्वृत्ता दात्तामित्रीनगरी इति। खलु, नाम तत्र यः देशः प्रकृते अस्माभिः साधयिष्यते सः स्त्रीलिङ्गे भवेत्, अपि च सः सौवीरदेशस्य
कश्चन भागविशेषः स्यात् अथवा साल्वदेशस्य कश्चन भागविशेषः स्यात् अथवा प्राग्देशस्य कश्चन भागविशेषः स्यात्। उपदेशः इति वा। उपदेशः नाम प्रवचनाख्यः उपदेशः न, परन्तु कस्मिंश्चित् प्रसिद्धप्रान्ते विद्यमानः देशविशेषः इति अर्थः। एवं किल। तर्हि कः विग्रहः कृतः? दत्तामित्रेण निवृत्ता दात्तामित्री नगरी इति। तर्हि तत्र दत्तामित्रः कश्चन, दत्तामित्र इति तृतीयान्तात् ऐ प्रत्ययः। एवं किल। तर्हि दत्तामित्र ञत्वात् आदिवृद्धिः, दात्तामित्र समीचीनं। त्र इत्यत्र विद्यमानस्य अकारस्य यस्य चेतनेन लोपः, दात्तामित्र। ऐ प्रत्ययः अत्र अस्ति इति कृत्वा टिड्ढाणै इत्यनेन सूत्रेण स्त्रियां ङीप्। दात्तामित्र ई, पुनः अकारलोपः, दात्तामितृ ई, दात्तामित्री इति रूपं तत्र भवति सिद्धम्। सम्यक्। तदेव व्याख्यातरा उक्तं टिड्ढ इति ङीप्, तत् स्पष्टीकृतमेव अस्माभिः। अग्रे आयान्तु। किं कथयति? साल्व इति मूले उक्तं खलु। साल्वे अर्थात् उदाह्रियते इति अर्थः। नाम साल्वे देशे गम्यमाने उदाह्रियते। तर्हि तत्र उच्यते वैधूमाग्नि इति उदाहरणं दीयते। एवं किल। तर्हि तत्र कथं विग्रहः? विधूमाग्निना निवृत्ता नगरी इति। तदेव व्याख्याता कथयन् अस्ति खलु। विधूमाग्निना कश्चन अस्ति, तस्य नाम किं? विधूमाग्निः। तेन निर्वृत्ता नगरी का? वैधूमाग्नि इति। तर्हि प्रकृते मूलशब्दः कः? विधूमाग्नि। तस्मात् विधूमाग्नि इत्यस्मात् शब्दात् कः प्रत्ययः? ऐ प्रत्ययः। विधूमाग्नि ऐ आदिवृद्धिः, वैधूमाग्नि अ भत्वात् इलोपः, वैधूमाग्न इति शब्दः सिद्धः भवति। अयन्तः खलु अयम्, ऐ प्रत्ययः खलु विहितः प्रकृतसूत्रेण। केन? सौवीरेषु साल्वप्राक्षु इत्यनेन। अयन्तः इति कृत्वा टिड्ढाणै अनेन ङीप्। अतः तत्र किमित्युच्यते? वैधूमाग्न ई अलोपः, वैधूमाग्नी। सुप्रत्ययः सस्य ऋतुविसर्गे सति वैधूमाग्नि नैव। सुप्रत्ययः हल्ङ्यादिना तस्य लोपः। यत् ङन्तः खलु अधुना, अतः हल्ङ्यादिना तस्य लोपे सति वैधूमाग्नि इति रूपं सिद्धं भवति। सम्यक्। तदेव उक्तवान् अग्रे ऐ ङीप्। नाम ऐ प्रत्यये सति ङीप् प्रत्ययो भवति। तत्सर्वम् अस्माभिः दृष्टम्। एवं किल। अग्रे कथयति प्राचीति। तत्र मूले उक्तं खलु प्राची। व्याख्याता कथयति प्राचीदेशे उदाह्रियते इत्यर्थः। किमुदाहृतं? माकन्दी इति। तर्हि कथं? नाम प्राचीदेशे, प्राग्देशे कश्चन, नाम प्राच्यां दिशि कश्चन देशविशेषः माकन्दः इति। एवं खलु। तत्र काचित् नगरी। अतः तत्र माकन्देन निर्वृत्ता नगरी। तदेव व्याख्याता कथयति माकन्देन निर्वृत्ता इत्यर्थः। नाम माकन्देन निर्वृता या नगरी, सा नगरी भवति माकन्दी। तर्हि तत्र किम्? आम्, माकन्द इत्यस्मात् शब्दात् अथवा माकन्द टा इति तृतीयान्तात् प्रकृते ऐ प्रत्ययः। माकन्द अ
पर्जन्यवल्लक्षणप्रवृत्त्या आदिवृद्धिः माकन्द दकारे अकारलोपः माकन्द माकन्द ततः ङीप् माकन्द इ माकन्दी इति तत्र भवति रूपं सिद्धम्। सम्यक्। ततः एतावान् एव विशेषः अस्मिन् सूत्रे भवति। इदानीम् अग्रे सूत्रमारभ्यते। अग्रिमं सुवास्त्वादिभ्योऽण् इति। तत्र विग्रहः कथमुच्यते इति चेत् पदच्छेदः आदौ सुवास्त्वादिभ्यः इति पञ्चमी विभक्तेः बहुवचनम् अण् अण् इति प्रथमा विभक्तेः एकवचनं। तत्र विग्रहः इत्थमुच्यते सुवास्तु आदिः येषां ते सुवास्त्वादयः तेभ्यः सुवास्त्वादिभ्यः सुवास्तुः आदिः येषां। समीचीनं। प्रकृते तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इत्येतत् सर्वमपि लभ्यते। सम्यक्। सूत्रार्थः स्पष्टः अस्ति। सुवास्त्वादिगणपठितेभ्यः शब्देभ्यः अण् इति प्रत्ययः भवति इति। परन्तु सुवास्त्वादिगणे के शब्दाः पठिताः एकवारं तेषां दर्शनं कुर्मः इति चेत् तत्र सुवास्तु सुवस्तु वर्णु उकारान्तः अस्ति वर्णु। तदनन्तरं भण्डु खण्डु शेवालिन् कर्पूरिन् विखण्डिन् गर्त कर्कश शकटीकर्ण कृष्णकर्ण कर्क कर्कन्धुमती गोह अहिसक्थ ये ते शब्दाः तस्मिन् सुवास्त्वादिगणे पठिताः वर्तन्ते। सम्यक्। किं कथयति ग्रन्थकारः अयोपवादः व्याख्याता तत्र कथयति अय इति ओरै इति अस्य अपवादः उकारान्तात् ऐ भवतु इति खलु उच्यते तेन। परन्तु प्रकृते उकारान्तः बहवः शब्दाः पठिताः वर्तन्ते पञ्चशाः सुवास्त्वादिगणे। तेभ्यः ऐ न स्यात् तेभ्यः अणेव स्यात् स्वरे विशेषः। अतः एतदर्थम् अपि एषः अण् आरभ्यते। अन्ये नाम उकारान्तभिन्नाः अपि शब्दाः पठिताः सन्ति। तेषु तत्तत् प्रयोजनमपि अस्माभिः ज्ञातव्यं। सम्यक्। अग्रे किं कथयति सौवास्तवं मूले उदाहृतं किल सुवास्तोः अदूरभवं सौवास्तवम् इति। सुवास्तु तत्र काचित् नदी वर्तते कश्चन नदीविशेषः वर्तते। प्रथमावृत्तौ पादटिप्पण्यां महामहोपाध्यायाः पण्डिताः युधिष्ठिरमीमांसकवर्याः लिखन्ति तत्र सुवास्तु इति स्वात् नद्याः नामान्तरं भवति। नाम अद्यत्वे स्वात् इति रूपेण व्यवह्रियते। या वर्तमाने अफगानिस्तान् इत्याख्यातदेशात् निर्गत्य सिन्धुनद्यां विलीना भवति। का नदी? सुवास्तु नदी। तैः इतिहासदृष्ट्यापि तत्र अत्र नाम अध्ययनं कृतं वर्तते। पाणिनीयकालीन भारतवर्ष इति हिन्दीभाषया एकः अतीव उपयोगी ग्रन्थः वर्तते। सः अवश्यम् अस्माभिः जीवने आसादनीयः पठनीयः च भवतु। तत्र एतादृशानि सर्वाणि अपि रहस्यानि ग्रन्थस्य कर्त्रा महता श्रमेण प्रतिपादितानि वर्तन्ते। अस्तु तर्हि सुवास्तोः अदूरभवं सौवास्तवं नाम सुवास्तुः काचित् नदी तस्याः समीपे एव अस्ति यत्
नगरं वा अथवा यत्किमपि तत् सौवास्तवम् इति भवति। सम्यक्। तर्हि सुवास्तु ङस् इत्यस्मात् इत्यस्मात् सुबन्तात् अण इति प्रत्ययः सुवास्तु अण नाम प्रातिपदिकसंज्ञा सुब्लुक् इत्यादिकं कृत्वा सुवास्तु अण आदिवृद्धिः सौवास्तु ओर्गुणः सौवास्तो अवादेशः सौवास्तव सौवास्तव सुप्रत्ययः अं पूर्वरूपं सौवास्तवम् इति रूपं सिद्ध्यति। समीचीनम्। तत्र एकमुदाहरणम् इतोपि उपस्थापयति। किं कथयति? वर्णो वारणवम् अर्थात् वर्णोशब्दादपि अणि सति वारणवम् इति रूपं भवति इत्यर्थः। मूलस्य अयमभिप्रायः। कथयति? वर्णोरदूरभवः वर्णोरदूरभवम् इत्यर्थः इति अस्ति। एषापि काचित् नदी वर्तते वर्णुः, तस्याः समीपे एव अस्ति, नाम बहु दूरे नास्ति, अदूरभव। अतः वर्णुशब्दात् तदेव अणप्रत्ययः पूर्ववत् आदिवृत्तिः ओर्गुणः अवादेशः वारणवम् इति रूपं सिद्ध्यति इत्यर्थः। एवं किल? अग्रे उच्यते अणग्रहणं नद्यां मतुपो बाधनार्थम् इति। तदेव व्याख्याता तत्र अवतरणिकां नाम तत्र भूमिकां कथयन् अस्ति अस्याः पङ्क्तेः अवगमनाय। किं कथयति? ननु ओरञ इत्येव सिद्धे पुनर्विधिसामर्थ्यादेव तद् अननुवृत्तौ अणिसिद्धे पुनरअणग्रहणं व्यर्थं। नाम प्रकृते अणग्रहणं न कर्तव्यं, सुवास्त्वादिभ्यः इत्येव वक्तव्यम्। पुनर्विधानसामर्थ्यादेव अय् इत्यस्य बाधः भविष्यति, अणः एव उत्सर्गस्य विधानम् अत्र भविष्यति। एवं खलु? तदेव कथयति ओरै इत्येव सिद्धे पुनर्विधिः सामर्थ्यादेव तद् अननुवृत्तौ अणिसिद्धे पुनः अणग्रहणं प्रकृते व्यर्थं स्यात् इत्युच्यते। अतः तत्र उच्यते अणग्रहणं व्यर्थं नास्ति भोः, एवं वैयर्थ्यं प्रतिपादयितुं न शक्यते। अतीव विचिन्त्य सूत्रकारेण अत्र अणग्रहणं कृतं वर्तते। कुतः? नद्यां मतुपो बाधनार्थं। नद्यां मतुपु इति 85तमं सूत्रम् अचिरेण पठिष्यते अग्रे खलु? तर्हि नदी विवक्षिता भवति यदि, तर्हि तत्र तस्मात् शब्दात् चातुरर्थिकः प्रत्ययः भवति। कः? मतुप् इति भवति इति तत्र उच्यते। प्रकृतेपि सुवास्तु इति नदीवाचकः शब्दः, वर्णु इत्यपि नदीवाचकः शब्दः वर्तते। एवं खलु? अतः सुवास्तु वर्णु आभ्यां शब्दाभ्याम् अथवा अत्र उकारान्ताः ये शब्दाः पठिताः नदीवाचकाः ये सन्ति, उकारान्ताः वा अन्ये वा, तेभ्यः मतुप् न भवतु, अणेव भवतु। अतः सुवास्त्वादिगणे तेषां पाठः कृतः। अतः प्रकृते अणग्रहणम् एतदर्थं क्रियते। अणग्रहणं यदि न क्रियेत, सुवास्त्वादिभ्यः इति एतावदेव सूत्रं यदि क्रियेत, तर्हि प्रकृते विशेषप्रत्ययग्रहणस्य असामर्थ्यात् विशेषतया यः प्रत्ययः नदीवाचकात् विहितः मतुः, सः अपि अत्र नदीवाचकेभ्यः स्यात्। तन्मा भूत् इति एतदर्थं प्रकृते विशेषेण अणग्रहणं कृतं। कृते तु अणग्रहणे केवलम् अणग्रहणमेव भवति इत्यर्थः। एवं खलु? इति तत्र कश्चन विशेषो भवति अत्र। सम्यक्। एवमेव अत्र गणे अन्यानि अपि उदाहरणानि अस्माभिः साधयितुं शक्यन्ते। यथा भण्डुशब्दः कस्मिन् अर्थे उपयुज्यते तदर्थं तु द्रष्टव्यं।
अनुसन्धानं कर्तव्यं किं तदपि नदीवाची एव वा अथवा भिन्नः अर्थः चेत् भाण्डवः नैव भाण्डवः इत्येव रूपं खाण्डवः शैवालिन शैवालः इति रूपं स्यात् यथा अणिसति इन् इति टेर् लोपः स्याद् वा तदपि द्रष्टव्यं शिखण्डिनः शैखण्डः गर्तगार्तः कर्कशकार्कश शकटीकरण शाकटीकरण कृष्णकर्ण कार्ष्णकर्ण कर्ककार्क कर्कन्धुमति कार्कन्धुमति गोः गौहः अहिसक्तः आहिसक्तः एवं रीत्या अन्यानि अपि उदाहरणानि अत्र अस्माभिः द्रष्टुं शक्यन्ते भवतु नाम तर्हि अद्यतनपाठे वयं सद्यः एतावन्तमेव विचारं कुर्मः इतः अग्रिमं विचारम् अग्रिमे पाठे वयं करिष्यामः अधुना तावत् अत्रैव वयं पाठस्य उपसंहरणं कुर्मः मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते एवञ्च अस्य चातुरर्थिकप्रकरणस्य अस्माकं क्रमे एषः तत्र द्वितीयः पाठः सम्पन्नतां गतः